वार्तावली वीक्षकेभ्यः नमः। अद्य वार्तावल्याः साक्षात्कारक्रमे कश्चन विशिष्टः अतिथिः अस्मत्समक्षं समुपस्थितः, यः तत्र शिक्षाशास्त्रविषये विशेषज्ञत्वं भजते। अतः राष्ट्रपतिशिक्षकपुरस्कारोपलब्धिक्रमे नाम उच्चशिक्षायां संस्कृतशिक्षकः कथं विशिष्टं प्रदर्शनं कर्तुमर्हति, तावत् एतस्यां दिशि अपि तत्र किमपि नवीनम् उद्भावितम्। असौ अस्ति अत्र उपस्थितः प्रोफेसर् नीलाभतिवारिवर्यः। महोदय नमस्कारः। धन्यवादः। मम प्रश्नः तत्र प्रथमः एषः एव, यत् राष्ट्रपतिशिक्षकपुरस्कारक्रमे उच्चशिक्षायां वस्तुतः संस्कृतशिक्षकः अपि तत्र पुरस्कृतः भवति इति नूनं संस्कृतसमाजाय गौरवास्पदं। तदनुभवविषये अहं ज्ञातुकामः। आदौ कस्यचित् शिक्षकस्य कृते यदा पुरस्कारः मिलति चेत् शिक्षकस्य गौरवं न, अहं भावयामि तत्र शिक्षकस्य ये शिक्षकाः आसन्, ये आचार्याः आसन्, गुरवः आसन्, अथ च ये छात्राः भवन्ति, तेषाम् एषः पुरस्कारः। उच्चशिक्षायां पूर्वं पुरस्कारः न भवति स्म। राष्ट्रीयशिक्षकपुरस्कारः इति नाम्ना पुरस्कारः दीयते, राष्ट्रपतिना पुरस्कारः एषः दीयते। तर्हि उच्चशिक्षायां द्वित्रिवर्षेषु त्रिचतुर्वर्षेषु एव अयं पुरस्कारः आरब्धः। तत्र संस्कृतक्षेत्रे अपि प्रायः IIT IIM जनाः पुरस्कारं प्राप्नुवन्ति, किन्तु कश्चन संस्कृतक्षेत्रे कार्यं कृत्वा अपि तैः सह गत्वा पुरस्कारं प्राप्तुं शक्नोति इति यदा मम कृते घोषणा जाता तदा मम आनन्दः तु आसीदेव, किन्तु यथा मया उक्तं सः आनन्दः मम कृते न आसीत्, सः आनन्दः मम गुरूणां कृते आसीत्, सः आनन्दः मम छात्राणां कृते आसीत्, सः आनन्दः एषः पुरस्कारः यत्र अहं कार्यं करोमि, यस्यां संस्थायाम् अहं कार्यं करोमि, केन्द्रीयसंस्कृतविश्वविद्यालयस्य कार्यसंस्कृतेः अयं पुरस्कारः वर्तते। यतोहि तत्कारणात् एव कार्यं कर्तुम् अवसरः लब्धः। संस्कृतस्य कृते यत्किमपि कर्तुं वयम् इच्छामः, अस्माकं शिक्षकत्वेन मुख्यं कार्यं भवति छात्राणां व्यक्तित्वनिर्माणं। सत्यं। तो अस्माकम् औट्पुट् किम् अस्ति चेत् अस्माकं छात्राः एव अस्माकम् औट्पुट् अस्ति। सत्यं। तो मम 1800 छात्राः शिक्षकाः सन्ति। अस्तु, सम्पूर्णे अपि देशे। तर्हि मम छात्राः अपि शिक्षकाः सन्ति इति मम कृते गौरवस्य विषयः। एवञ्च उत्तमः अनुभवः तु अस्ति एव। अस्तु, ITAP फॉर संस्कृत नाम इत्येषः कश्चन नूतनः विशिष्टः उपक्रमः भवतैव आरब्धः, यथा अहं तत्र जानामि। तद्विषये अपि विशिष्य अस्मदीयदर्शकान् ज्ञापयतु, कः एषः विशिष्टः उपक्रमः? एकीकृतशिक्षकशिक्षाकार्यक्रमः। अयं कार्यक्रमः वस्तुतः राष्ट्रीयशिक्षानीतौ विशेषरूपेण प्रस्तुतः। शिक्षकशिक्षा एषः महत्त्वपूर्णः एकः पक्षः अस्ति। वयं सर्वे इच्छामः यत् अस्माकं बालकानां कृते उत्तमा शिक्षा स्यात्, किन्तु उत्तमां शिक्षां प्रदातुं शिक्षकाः कुतः आगच्छेयुः। अतः शिक्षकाणां शिक्षा अपि तादृशी स्यात्। यद् शिक्षकशिक्षायाः ये कार्यक्रमाः प्रायः प्रचलिताः, BEd इत्यादयः, तत्र नान् अटेण्डिङ्ग् इति बहुत्र तथा स्थितिः वर्तते। बहुषु संस्थासु तथा स्थितिः आसीत्। इदानीं NCT यत्र, किन्तु इदानीं तत्र बहु नियन्त्रणं कृतम् अस्ति। NCT संस्था अपि बहु सम्यक्तया तत्र कार्यं कुर्वती अस्ति। अतः भारतसर्वकारेण चिन्तितं, राष्ट्रीयशिक्षानीतौ अपि प्रतिपादितं यत् चतुर्वर्षीय अयं कार्यक्रमः स्यात्। शिक्षानीतितः प्राक् मध्यप्रदेशे महर्षि पाणिनि संस्कृतविश्वविद्यालयः वर्तते। तत्र प्रथमः संस्कृतविश्वविद्यालयः आसीत् यत्र चतुर्वर्षीय एषः शिक्षाकार्यक्रमः अस्माभिः आरब्धः आसीत्। तस्मिन् समये अहं तत्र कार्यपरिषदि आसम्। एवं तत् पाठ्यक्रमं, तत् कार्यक्रमं आरब्धयितुं संयोजकत्वेन अहं तत्र कार्यं कृतवान्। कदा एषः 16 NEP-तः प्राक् 2016-2017 वर्षे एवं तस्मिन् समये तत्र कार्यक्रमः आरब्धः, किन्तु तस्य स्वरूपः किञ्चित् भिन्नः आसीत्। इदानीं शिक्षानीतेः अनन्तरं ITAP नाम्ना एषः कार्यक्रमः आगतः। किमस्ति, सर्वेषु विषयेषु अथवा सर्वेषु क्षेत्रेषु यदा जनाः वृत्तिमिच्छन्ति तदा 12शी कक्षानन्तरमेव कश्चन चिकित्सकः भवितुम् इच्छति चेत् तत् नीट् दत्त्वा सः MBBS करोति। कश्चन यदि अभियन्ता भवितुम् इच्छति चेत्
जेई दत्त्वा सः 12शी कक्षानन्तरं किन्तु यः स्नातकं कृत्वा अग्रे किं करोमि इति यदा कस्यचित् मनसि भवति तदा किमपि नास्ति चेत् शिक्षकः भवामि, B.Ed करोमि, तथा स्थितिः आसीत्। अतः उत्तमाः योग्याः शिक्षकाः आगच्छेयुः, तदर्थं 12शी कक्षायामेव एषः अंशः चेतव्यः। ITEP कार्यक्रमः तस्मिन् दिशि वर्तते। पुनः जनरल् ITEP तु भारतसर्वकारेण NCT द्वारा आरब्धमेव आसीत्, इदानीमपि चलति। अहं यदा विभागाध्यक्षत्वेन कार्यं करोमि स्म केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपाल् परिसरे, तत्र प्रथमतया अस्माभिः तत्र संस्कृतक्षेत्रे अस्माकं विश्वविद्यालये एषः कार्यक्रमः स्वीकृतः। तत्र जनरल् कार्यक्रमः आसीत्। इदानीम् NCT इत्यनया संस्थया सह अस्माभिः कार्यं कृत्वा ITEP फॉर संस्कृत एजुकेशन, भारते ये संस्कृतमहाविद्यालयाः, संस्कृतविश्वविद्यालयाः, संस्कृतसंस्थाः सन्ति, सर्वत्र चतुर्वर्षीय एषः कार्यक्रमः गच्छेत्। तत्र सः साहित्यं, व्याकरणं, ज्योतिषं, दर्शनं यत् शास्त्राध्ययनम् अस्ति तत् शास्त्रस्य अपि सम्यक्तया अध्ययनं कुर्यात्। अथ च शास्त्र अध्ययनेन सह उत्तमशिक्षकः भवेत्, तदर्थमपि प्रशिक्षणं प्राप्नुयात्। अतः द्वयोः समन्वयं कृत्वा एषः कार्यक्रमः रचितः। कदाचित् अग्रिमेषु वर्षेषु अथवा अस्मिन्नेव वर्षे NCT द्वारा अस्य पोर्टल् उद्घाटनमपि भवति इति। प्रायशः शिक्षायाः तत्र नाम कार्यक्रमः यः भवति तत्र केवलं माध्यमिकशिक्षार्थं वा भवति, कथञ्चित् एवम् अनुभूयते भवता यत् उच्चतरशिक्षायाम् अथवा उच्चशिक्षायामपि तथा विधः उपक्रमः कश्चन भवेत्? हाँ, इति उत्तमः प्रश्नः। माध्यमिकशिक्षायां विद्यालयशिक्षायां तु शिक्षकशिक्षायै प्रयत्नः अस्ति एव, एते कार्यक्रमाः सन्ति एव। उच्चशिक्षायामपि यदा राष्ट्रीयपात्रतापरीक्षा यथा वर्तते अथवा तादृशाः यथा अनुसन्धानं कार्यम् अस्ति, यतोहि उच्चशिक्षायाः ये विषयाः सन्ति तस्य कार्यत्रयं प्रमुखता इति अहं भावयामि। तत्र शिक्षणं, अनुसन्धानं, प्रसारश्च, एक्स्टेन्शन् इति यत् अनुसन्धानं कृतं तस्य प्रसारश्च। अतः तत्रत्य काचित् शिक्षणपद्धतिः भिन्ना। तत्र अनुसन्धान यथा शिक्षानीतौ अपि इदानीम् उक्तं यत् ग्रेजुएशन् अपि कश्चन करोति चेत् ग्रेजुएशन् अनन्तरं 4 स्नातकं कृत्वा साक्षात् सः PhD मध्ये गन्तुम् अर्हति। किन्तु कथम् अर्हति, यदा तस्य 4 स्नातके ग्रेजुएशन् वित् ऑनर्स एंड रिसर्च इति स्यात्। संस्कृतक्षेत्रे अपि वयं तस्य आरम्भः अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालये अस्माकं कुलपतीनां मार्गदर्शने, वर्खेडी महोदयानां मार्गदर्शने तत्र एतादृशाः पाठ्यक्रमाः अस्माभिः इदानीम् आरब्धाः, अस्माकं नासिक् परिसरे अपि आरब्धाः। तथा तथापि नाम सङ्क्रान्तिः नाम यथा भवति सर्वेभ्यः नाम सुकरा तथा सङ्क्रान्तिः न भवति। नाम शिक्षणे तत्पराः ते भवन्ति, अनुसन्धाने तत्पराः भवन्ति, प्रसारयितुमपि तत्पराः भवन्ति, परन्तु कथञ्चित् अन्वितिः नाम तत्रापि गच्छेत् एतदर्थमपि इदानीं नास्ति, भविष्ये कदाचित् भवितुमर्हति। अवश्यम् तद् अस्ति एव। अहं यदा उक्तवान् यद् इदानीम् अहम् एकं वदामि, शास्त्राध्ययनं यदा भवति स्नातकस्तरे वा स्नातकोत्तरस्तरे, वयं प्रायः शास्त्रस्य अध्ययनं कुर्मः, सम्यक्तया कुर्मः, नास्ति तत्र संशयः। अस्माकं पण्डिताः सा परम्परा अस्ति एव। किन्तु केवलं शास्त्रसंरक्षणं पर्याप्तं वा? न, शास्त्राणां प्रयोगः अपि भवेत्। सत्यं। तो इदानीं शास्त्राणां शिक्षणेन सह तस्य प्रयोगपक्षः अपि अस्माभिः अङ्गीकृतः। अस्माकं विश्वविद्यालये तत्र शास्त्र अध्ययने अपि अस्माभिः 40% वेटेज प्रायोगिकगतिविधीनां कृते दत्तमस्ति। स्वशास्त्रे प्रयोगः करणीयः, प्रतिपत्रे प्रतिसत्रार्धे, तथा चेत् प्रयोगपक्षः तत्र आगच्छति। यदि एतादृशं कार्यं करणीयं चेत् प्रशिक्षणम् आवश्यकं। यथा भवतां प्रश्नः, तत् प्रशिक्षणं दातुं वयं यत्नं कुर्मः। तदर्थम् अभिविन्यासकार्यक्रमाः, कार्यशालाः, सङ्गोष्ठयः, यथा मया उक्तम् अत्र शोध इति मुख्यं कार्यं वर्तते, एक्स्टेन्शन् इति मुख्यं कार्यं वर्तते। अतः कार्यशालाद्वारा वा सङ्गोष्ठीद्वारा वा प्रशिक्षणद्वारा अथवा भिन्नभिन्नकार्यक्रममाध्यमेन एतत् कार्यम् उच्चशिक्षायामपि भवति एव। अस्तु, बहु सम्यक्। तर्हि मन्ये तत्र भवदीय वचांसि श्रुत्वा येऽपि संस्कृतप्रियाः ये सन्ति ते अथवा शास्त्रप्रियाः येऽपि सन्ति ते नाम सर्वे शिक्षकाः एव नाम ते प्रेरिताः भूत्वा किमपि नूतनं ज्ञातवन्तः स्युः इति अहं भावयामि। तावत् दर्शकपक्षतः अथा नाम वार्तावलिगणपक्षतः च अहम् अत्र भवते धन्यवादान् समर्पयामि, नमश्च करोमि। धन्यवादः।